श्रीहयग्रीवाय नमः। ॐ अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, स च सर्वान् समानीय वानरान् वानरऋषभः दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजम् दिदृक्षुर्जनकात्मजम् ततो गृध्रस्य वचनात् शतयोजनविस्तीर्णम् पुप्लुवे लवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालिताम् ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गताम् निवेद्य च प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेही मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षञ्च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुक्तमात्मानं
ज्ञात्वा पैतामहाद्वरात् ज्ञात्वा पैतामहाद्वरात् मर्षयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया ततो दग्ध्वा पुरीं लङ्काम् ऋते सीतां च मैथिली रामाय प्रियमाख्यातुम् पुनरायान्महाकपिः सोभिगम्य महात्मानम् कृत्वा रामं प्रदक्षिणम् न्यवेदयदमेयात्मा दृष्टा सीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरं महोदधेः समुद्रं क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानम् समुद्रः सरितां पतिः समुद्रवचनाच्चैव नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्काम् हत्वा रावणमाहवे रामसीतामनुप्राप्य परां व्रीडामुपागमत् तामुवाच ततो रामः तामुवाच ततो रामः
परुषं जनसंसदि अमृष्यमाणा सा सीता विदेशज्वलनं सति ततोऽग्निवचनात् सीताम् ज्ञात्वा विगतकल्मषाम् बभौ रामः संप्रहृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरम् सदेवर्षिगणं तुष्टम् राघवस्य महात्मनः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकं रामः हनूमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् पुनराख्यायिकां जल्पन्
सुग्रीवसहितस्तदा पुष्पकं तत्समारुह्य पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नघः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टमुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयोह्यरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं केचित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवानित्यम् भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सुमज्जन्ति जन्तवः नवातजं भयं किञ्चित् नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिताः सर्वे यथा कृतयुगे तथा
अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवाङ्कोट्ययुतं दत्त्वा विद्वद्भ्यो विधिपूर्वकम् असंख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशांशतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नम् पुण्यं वेदैश्च सम्मितम् यः पठेद् रामचरितम् सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यम् पठन् रामायणं नरः सपुत्रपौत्र
सगणः सपुत्रपौत्रसगणः स्वर्गे महीयते पठन्द्विजो वागृषभत्वमीयात् स्यात्क्षत्रियो भूमिपतित्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिक्जनः पुण्यफलत्वमीयात् वणिक्जनः पुण्यफलत्वमीयात् इति श्रीरामायणे बालकाण्डे श्रीमद्वाल्मीकीये बालकाण्डे नारदवाक्यं नाम प्रथमः सर्गः श्री सीता शत्रुघ्नहनुमत्समेत श्री रामचन्द्र परब्रह्मणे नमः श्रीमते रामानुजाय नमः।